दशमस्कन्धः अथ त्रयस्त्रिंशोऽध्यायः 33rd chapter. श्रीशुक उवाच इत्थं भगवतो गोप्यः श्रुत्वा वाचः सुपेशलाः जहुर्विरहजं तापं तदङ्गोपचिताशिशः तत्रारभत गोविन्दो रासक्रीडाम् अनुव्रतैः स्त्रीरत्नैरन्वितः प्रीतैः अन्योन्याबद्धबाहुभिः रासोत्सवः सम्प्रवृत्तो गोपीमण्डलमण्डितः योगेश्वरेण कृष्णेन तासा मध्ये द्वयोर्द्वयोः प्रविष्टेन गृहीतानां कण्ठे स्वनिकटं स्त्रियः यं मन्येरन्नभस्तावत् विमानशतसङ्कुलं दिवौकसां सदाराणाम् औत्सुक्या बृहदात्मनां ततो दुन्दुभयो नेदुः निपेतुः पुष्पवृष्टयः जगुर्गन्धर्वपतयः सस्त्रीकास्त्यद्यशोबलं वलयानां नूपुराणां किङ्किणीनां च योषितां सप्रियाणाम् अभूच्छब्दः तुमुलो रासमण्डले तत्रातिशुभेताभिः भगवान् देवकीसुतः मध्ये मनीनां हैमानां महामरकतो यता पादन्यासैर्भुजविदुतिभिः सस्मितैर्भ्रूविलासैः भज्यन्मध्ये स्थलकुचपटैः कुण्डलैर्गण्डलोलैः स्विद्यन्मुख्यकबररशनाग्रन्थयः कृष्णवध्वो गायन्त्यस्तं तडितैवता मेघचक्रे विरेजुः उच्चे जगुर्नृत्यमाना रक्तकण्ठ्योरतिप्रियाः कृष्णाभिमर्शमुदिता यद्गीतेनेदमावृतं काचित् समं मुकुन्देन स्वरजातिरमिश्रिताः उन्निन्ये पूजिता तेन प्रियता साधु साध्विति तदेव ध्रुवमुन्निन्ये तस्यै मानं च बह्वदात् काचित्रासपरिश्रान्ता पार्श्वस्थस्य गदावृदः जग्राहबाहुना स्कन्दं श्लतत्वलयमल्लिका तत्रैकां सगतं बाहुं कृष्णस्योत्पलसौरभं चन्दनालिप्तमाग्राय हृष्टरोमाचुचुम्बः कस्याश्चिन्नाट्यविक्षिप्त कुण्डलत्विषमण्डितं गण्डं गण्डे सन्ददथ्या अतात्ताम्बूलचर्वितं नृत्यन्ती गायती काचित् कूजन्नूपुरमेखला पार्श्वस्थाच्युतहस्ताब्जं श्रान्तादात्स्तनयो शिवं गोप्यो लब्ध्वाच्युतं कान्तं श्रिय एकान्तवल्लभं गृहीतकण्ड्यः तद्धोर्भ्यां गायन्त्यस्तं विजग्रिरे कर्णोत्पलालकविटङ्कपोलघर्णवक्तश्रियो वलयनूपुरघोषवाद्यैः गोप्यः समं भगवता नडुतुस्पकेशस्रस्रजो भ्रमरगायकरासगोष्ठ्यां रासविहारिलालिखी जय एवं परिष्पङ्गकरा विमर्शस्तिक्ते क्षणोद्धामविलासहासैः रेमे रमेशो व्रजसुन्दरीभिः यथार्भकः स्वप्रतिबिम्बविभ्रमः तदङ्गसङ्गप्रमुदाकुलेन्द्रियाः केशान्दुकूलं कुचपट्टिकाम्बा नाजः प्रतिव्योडुमलं व्रजस्त्रियो विस्त्रस्तमालाभरणा कुरुद्वः कृष्णविक्रीडितं वीक्ष्य मुमुहुः केचरस्त्रियः कामार्दिता शशाङ्कश्च सगनो विस्मितोऽभवत् कृत्वा तावन्तमात्मानं यावतीर्गोपयोषितः रेमे स भगवान् ताभिः आत्मा रामोऽपि लीलया तासामतिविहारेण श्रान्तानां वदनानि सह प्रामृजत्करुणः प्रेम्णा शन्तमेनाङ्गपाणिना गोप्यस्फुरत्पुरटकुण्डलकुन्तलद्विङ्गण्डश्रिया सुतितहासनिरीक्षणेन मानं ददत्यर्षभस्य जगुकृतानि पुण्यानि तत्कररुहस्पर्शः प्रमोदाः तावेर्यतश्रममपोहितुमङ्गसङ्गगृष्टस्रजस्य कुचकुङ्कुमरञ्जितायाः गन्धर्वपालिभिरनुद्रुत आविशद्वाः श्रान्तो गजीभिरिबराडिव भिन्नसेतुः सोम्यस्यलं युवतिभिः परिसिच्यमानः प्रेम्णेक्षितः प्रहसति बिरितस्ततोङ्ग वैमानिकै कुसुमवर्षिभिरीड्यमानो
रेमे स्वयं स्वरतिरत्र गजेन्द्रलीलः ततश्च कृष्णोपवने जलस्थलः प्रसूनगन्धानिलजुष्टदिक्तटे चचार भृङ्गभ्रमदागणावृतो यथा मधुच्चिद्विरदः करेणुभिः एवं शशाङ्कांशु विराजिता निशाः स सत्यकामोऽनुरताबलागणः शिशेव आत्मन्यवरुद्धसौरतः सर्वाः शरत्काव्यकथारसाश्रयाः राजोवाच संस्थापनाय धर्मस्य प्रशमायेतरस्य च अवतीर्णो हि भगवान् अंशेन जगदीश्वरः स कथं धर्मसेतूनां वक्ता कर्ताभिरक्षिता प्रतीपम् आचरद्ब्रह्मण् परदाराभिमर्शनम् आप्तकामो यदुपतिः कृतवान् वै जुगुप्सितम् किमभिप्राय एतं नः संशयं छिन्दि सुव्रत श्रीशुक उवाच धर्मव्यतिक्रमो दृष्ट ईश्वराणां च साहसम् तेजीयसां न दोषाय वन्ये सर्वभुजो यथा नैतत् समाचरे जातु मनसापि ह्यनीश्वरः विनश्यति आचरन्मौढ्यात् यथा रुद्रोब्धिजं विषम् ईश्वराणां वचः सत्यं तथैवाचरितं क्वचित् तेषां यत्स्ववचो युक्तं बुद्धिमान् तत् समाचरेत् कुशलाचरितेनैषामिह स्वार्थो न विद्यते विपर्ययेण वानर्थः निरहङ्कारिणां प्रभो किमुदा किल सत्त्वानां तिर्यन्मर्त्यदिवौकस ईशितुश्च शितव्यानां कुशलान्वयः यत्पादपङ्कजपरागनिषेव तृप्ता योगप्रभावविदुता किल कर्मबन्धाः स्वैरं चरन्ति मुनयोऽपि न नक्यमानाः तस्येच्छया तव पुषः कुत एव बन्धः गोपीनां तत्पतीनां च सर्वेषामेव देहिनां योऽन्तश्चरितसोऽध्यक्षः क्रीडनेनेह देहभाक् अनुग्रहाय भूतानां मानुषं देहमास्थितः भजते तादृशी क्रीडा या श्रुत्वा तत्परो भवेत् नासूयन् खलु कृष्णाय मोहितास्तस्य मायया मन्यमाना स्वपार्श्वस्थान् स्वान् दारान् व्रजोकसः ब्रह्मरात्रौ उपावृत्ते वासुदेवानुमोदिताः अनिच्छन्त्यो ययुर्गोप्यः स्वगृहान् भगवत्प्रियाः विक्रीडितं व्रजवधूभिरिदं च विष्णोः श्रद्धान्वितोऽनुशृणुयात् अथ वर्णयेद्यः भक्तिं परां भगवती प्रतिलभ्य कामं हृद्रोगमाश्वपहिनोति अचिरेण धीरः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडा वर्णनं नाम त्रयस्त्रिंशोऽध्यायः। श्री हरये नमः, श्री हरये नमः, श्री हरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। रासविहारी लाल की जय, प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।